हरिः ओम्। नित्यागतानन्त नित्यानन्दिनी जनरञ्जिनी नित्यप्रकाशिनी चैव स्वप्रकाशस्वरूपिणी महालक्ष्मीर्महाकाली महाकन्या सरस्वती भोगवैभवसन्धात्री भक्तानुग्रहकारिणी ईशावास्या महामाया महादेवी महेश्वरी हृल्लेखा परमाशक्तिर्मातृका बीजरूपिणी नित्यानन्दा नित्यबोधा नादिनी जनमोदिनी सत्यप्रत्ययनी चैव स्वप्रकाशात्मरूपिणी त्रिपुरा भैरवी विद्या हंसा वागीश्वरी शिवा वाग्देवी च महारात्रि कालरात्रिस्त्रिलोचना भद्रकाली कराळी च महाकाली तिलोत्तमा काली कराळवक्त्रान्त कामाक्षी कामदा शुभा चण्डिका चण्डरूपेशा चामुण्डा चक्रधारिणी त्रैलोक्यजननी देवी त्रैलोक्य विजयोत्तमा सिद्धिलक्ष्मीः क्रियालक्ष्मीर्मोक्षलक्ष्मीः प्रसादिनी उमा भगवती दुर्गा चान्द्री दाक्षायणी शिखा प्रत्यङ्गिराधरा वेला लोकमाता हरिप्रिया पार्वती परमा देवी ब्रह्मविद्या प्रदायिनी अरूपा बहुरूपा च विरूपा विश्वरूपिणी पञ्चभूतात्मिका वाणी परमात्मात्मिका परा कालिमा पञ्चिका वाग्मी हविः प्रत्यधिदेवता देवमाता सुरेशाना वेदगर्भाम्बिका धृतिः सङ्ख्या जातिः क्रिया शक्तिः प्रकृतिर्मोहिनी मही यज्ञविद्या महाविद्या गुह्यविद्या विभावरी ज्योतिष्मती महामाता सर्वमन्त्रफलप्रदा दारिद्र्यध्वंसिनी देवी हृदयग्रन्थिभेदिनी सहस्रादित्य सङ्काशा चन्द्रिका चन्द्ररूपिणी अकारादिक्षकारान्त मातृका सप्तमातृका गायत्री सोमसम्भूतिः सावित्री प्रणवात्मिका शाङ्करी वैष्णवी ब्राह्मी सर्वदेव नमस्कृता सेव्य दुर्गा कुबेराक्षी करवीरनिवासिनी जया च विजया चैव जयन्ती चापराजिता कुब्जिका कालिका शस्त्री वीणा पुस्तकधारिणी सर्वज्ञशक्तिः स्त्रीशक्तिः ब्रह्म विष्णु शिवात्मिका इडा पिङ्गलिका मध्ये मृणाली तन्तुरूपिणी यज्ञेशानी प्रथा दीक्षा दक्षिणा सर्वमोहिनी अष्टाङ्गयोगिनी देवी निर्बीजध्यानगोचरा सर्वतीर्थस्थिता शुद्धा सर्वपर्वतवासिनी वेदशास्त्रप्रमा देवी षडङ्गाधिपदक्रमा शिवा धात्री शुभानन्द यज्ञकर्मस्वरूपिणी व्रतिनी मेनका देवी ब्रह्माणि ब्रह्मचारिणी एकाक्षरा परा तारा भवबन्धविनाशिनी विश्वम्भरा धराधारा निराधाराधिकस्वरा राकाकूहूरमावास्या पूर्णिमानुमति द्युतिः सिनीवाली शिवावश्या वैश्वदेवी पिशङ्गिला पिप्पला च विशालाक्षी रक्षोऽग्नि वृष्टिकारिणी दुष्टविद्राविणी देवी सर्वोपद्रवनाशिनी शारदा शरसन्धात्री सर्वशास्त्रस्वरूपिणी युद्धमध्यस्थिता देवी सर्वभूतप्रभञ्जिनी अयुद्धा युद्धरूपा च शान्ता शान्तस्वरूपिणी गङ्गा सरस्वती वेणी यमुना नर्मदा पगा समुद्रवसनावासा ब्रह्माण्डश्रेणिमेखला पञ्चवक्त्रा दशभुजा शुद्धस्फटिकसन्निभा रक्ता कृष्णा सिता पीता सर्ववर्णा निरीश्वरी कालिका चक्रिका देवी सत्या तु वटुका स्थिता तरुणी वारुणी नारी ज्येष्ठा देवी सुरेश्वरी विश्वम्भराधरा कर्त्री गणार्गणविभञ्जनी सन्ध्या रात्रिर्दिवा ज्योत्स्ना कला काष्ठानिमेषिका ऊर्वी कात्यायनी शुभ्रा संसारार्णवतारिणी कपिला कीलिका शोका मल्लिका वनमालिका देविका नन्दिका शान्ता भञ्जिका भयभञ्जिका। कौशिकी वैदिकी देवी गौरी रूपाधिका दिवाः। दिग्वस्त्रा नववस्त्रा च कन्यका कमलोद्भवा। श्रीसौम्यलक्षणातीत दुर्गा सूत्रप्रबोधिका। श्रद्धा मेधा कृतिः प्रज्ञा धारणा कान्तिरेव च। श्रुतिस्मृतिर्धृतिर्धन्या भूतिरिष्टर्मनीषिणी। विरक्तिर्व्यापिनी माया सर्वमाया प्रभञ्जनी। माहेन्द्री मन्त्रिणी सिंही चेन्द्रजालस्वरूपिणी। अवस्थात्रय निर्मुक्ता गुणत्रय विवर्जिता। ईषणत्रय निर्मुक्ता सर्वरोगविवर्जिता। योगिध्यानान्तगम्या च योगध्यानपरायणा। त्रयी शिखा विशेषज्ञा वेदान्तज्ञानरूपिणी। भारती कमला भाषा पद्मा पद्मावती कृतिः। गौतमी गोमती गौरी ईशाना हंसवाहिनी। नारायणी प्रभाधारा जाह्नवी शङ्करात्मजा। चित्रघण्टा सुनन्दा श्रीर्मानवी मनुसम्भवा। स्तम्भिनी क्षोभिणी मारी ब्राह्मिणी शत्रुमारिणी। मोहिनी द्वेषिणी वीरा अघोरा रुद्ररूपिणी। रुद्रैकादशिनी पुण्या कल्याणी लाभकारिणी। देवदुर्गा महादुर्गा स्वप्नदुर्गाष्टभैरवी। सूर्यचन्द्राग्निनेत्रा च ग्रहनक्षत्ररूपिणी। बिन्दुनादकलातीता बिन्दुनादकलात्मिका। दशवायुजयाकारा कला षोडश संयुता। काश्यपी कमला देवी नादचक्रनिवासिनी। मृडाधारा स्थिरा गुह्या देविका चक्ररूपिणी। अविद्या शार्वरी भुञ्जा जम्भासुरनिबर्हिणी। श्रीकाया श्रीकला शुभ्रा कर्म निर्मूलकारिणी। आदिलक्ष्मीर्गुणाधारा पञ्चब्रह्मात्मिका परा। श्रुतिर्ब्रह्ममुखावासा सर्वसम्पत्तिरूपिणी। मृतसञ्जीविनी मैत्री कामिनी कामवर्जिता। निर्वाणमार्गदा देवी हंसिनी काशिका क्षमा। सपर्या गुणिनी भिन्ना निर्गुणा खण्डिता शुभा। स्वामिनी वेदिनी शक्या शाम्भरी चक्रधारिणी। दण्डिनी मुण्डिनी व्याघ्री शिखिनी सोमसंहतिः। चिन्तामणि चिदानन्दा पञ्चबाणा प्रबोधिनी। बाणश्रेणिः सहस्राक्षी सहस्रभुजपादुका। सन्ध्या बलिस्त्री सन्ध्याख्या ब्रह्माण्डमणिभूषणा। वासवी वारुणी सेना कुलिका मन्त्ररञ्जनी। जितप्राणस्वरूपा च कान्ता काम्यवरप्रदा। मन्त्रब्राह्मण विद्यार्था नादरूपा हविष्मती। अथर्वणी श्रुतिः शून्या कल्पना वर्जिता सती। सत्ता जातिः प्रमामेया प्रमितः प्राणदा गतिः। अपर्णा पञ्चवर्णा च सर्वदा भुवनेश्वरी। त्रैलोक्यमोहिनी विद्या सर्वधात्रीक्षराक्षरा। हिरण्यवर्णा हरिणी सर्वोपद्रवनाशिनी। कैवल्यपदवीरेखा सूर्यमण्डलसंस्थिता। सोममण्डलमध्यस्था वह्निमण्डलसंस्थिता। वायुमण्डलमध्यस्था व्योममण्डलसंस्थिता। चक्रिका चक्रमध्यस्था चक्रमार्गप्रवर्तिनी। कोकिला कुलचक्रेशा पक्षतिः पङ्क्तिपावनी। सर्वसिद्धान्तमार्गस्था षड्वर्णा वरवर्जिता। शतरुद्रहरा हन्त्री सर्वसंहारकारिणी। पुरुषा पौरुषी तुष्टिः सर्वतन्त्रप्रसूतिका। अर्धनारीश्वरी देवी सर्वविद्याप्रदायिनी। भार्गवी याजुषी विद्या सर्वोपनिषदा स्थिता। व्योमकेशाखिलप्राणा पञ्चकोशविलक्षणा। पञ्चकोशात्मिका प्रत्यक् पञ्चब्रह्मात्मिका शिवा। जगज्जरा जनित्री च पञ्चकर्म प्रसूतिका। वाग्देव्याभरणाकारा सर्वकाम्यस्थिता स्थितिः। अष्टादश चतुष्षष्टि पीठिका विद्यया युता। कालिका कर्षण श्यामा यक्षिणी किन्नरेश्वरी। केतकी मल्लिका शोका वाराही धरणी ध्रुवा। नारसिंही महोग्रास्या भक्तानामार्तिनाशिनी। अन्तर्बला स्थिरा लक्ष्मीर्जरा मरणनाशिनी। श्रीरञ्जिता महाकाया सोमसूर्याग्निलोचना। अदितिर्देव माता च अष्टपुत्राष्टयोगिनी। अष्टप्रकृतिरष्टाष्टविभ्राजद्विकृताकृतिः। दुर्भिक्षध्वंसिनी देवी सीता सत्या च रुक्मिणी। ख्यातिजा भार्गवी देवी देवयोनिस्तपस्विनी। शाकम्भरी महाशोणा गरुडोपरि संस्थिता। सिंहगा व्याघ्रगा देवी वायुगा च महाद्रिगा। अकारादिक्षकारान्तः सर्वविद्यादिदेवता। मन्त्रव्याख्यान निपुणा ज्योतिषशास्त्रैकलोचना। इडा पिङ्गलिका मध्या सुषुम्ना ग्रन्थिभेदिनी। कालचक्राश्रयोपेता कालचक्रस्वरूपिणी। वैशारदी मतिश्रेष्ठा वरिष्ठा सर्वदीपिका। वैनायकी वरारोहा श्रोणिवेला बहिर्दळा। जम्भिनी जृम्भिणी जृम्भकारिणी गणकारिका। शरभी चक्रिकानन्ता सर्वव्याधिचिकित्सका। देवकी देवसङ्काशा वारिधिः करुणाकरा। शर्वरी सर्वसम्पन्ना सर्वपापप्रभञ्जिनी। एकमात्रा द्विमात्रा च त्रिमात्रा च तथा परा। अर्धमात्रा परा सूक्ष्मा सूक्ष्मार्थार्थपरा परा। एकवीरा विशेषाख्या षष्ठी देवी मनस्विनी। नैष्कर्म्या निष्कळा लोका ज्ञानकर्माधिका गुणा। बन्धुरानन्द सन्दोहा व्योमकारा निरूपिता। गद्यपद्यात्मिका वाणी सर्वालङ्कार संयुता। साधुबन्धपदन्यासा सर्वौका घटिकावलिः। षट्कर्मी कर्कशाकारा सर्वकर्म विवर्जिता। आदित्यवर्णा चापर्णा कामिनी वररूपिणी। ब्रह्माणि ब्रह्म सन्तान वेदा वागीश्वरी शिवा। पुराण न्याय मीमांसा धर्मशास्त्रागमश्रुता। सद्यो वेदवती सर्वा हंसी विद्याधिदेवता। विश्वेश्वरी जगद्धात्री विश्वनिर्माणकारिणी। वैदिकी वेदरूपा च कालिका कालरूपिणी। नारायणी महादेवी सर्वतत्त्वप्रवर्तिनी। हिरण्यवर्णरूपा च हिरण्यपदसम्भवा। कैवल्यपदवी पुण्या कैवल्यज्ञानलक्षिता। ब्रह्मसम्पत्तिरूपा च ब्रह्मसम्पत्तिकारिणी। वारुणी वारुणाराध्या सर्वकर्मप्रवर्तिनी। एकाक्षरपरायुक्ता सर्वदारिद्र्यभञ्जिनी। पाशाङ्कुशान्विता दिव्या वीणा व्याख्याक्षसूत्रभृत्। एकमूर्तिस्त्रयी मूर्तिर्मधुकैटभभञ्जनी। साङ्ख्या साङ्ख्यावती ज्वाला ज्वलन्ती कामरूपिणी। जाग्रती सर्वसम्पत्तिः सुषुप्ता स्वेष्टदायिनी। कपालिनी महादंश्रा भ्रुकुटी कुटिलानना। सर्वावासा सुवासा च बृहत्सृष्टिश्च शक्वरी। छन्दो गणप्रतिष्ठा च कल्माषी करुणात्मिका। चक्षुष्मती महाघोषा खड्गचर्मधरा शनिः। शिल्पवैचित्र्यविद्योता सर्वतो भद्रवासिनी। अचिन्त्यलक्षणाकारा सूत्रभाष्यनिबन्धना। सर्ववेदार्थसम्पत्तिः सर्वशास्त्रार्थमातृका। अकारादिक्षकारान्तः सर्ववर्णकृतस्थला। सर्वलक्ष्मीः सदानन्दा सारविद्या सदाशिवा। सर्वज्ञा सर्वशक्तिश्च खेचरी रूपगोच्छ्रिता। अणिमादिगुणोपेता पराकाष्ठा परागतिः। हंसयुक्ता विमानस्था हंसारूढा शशिप्रभा। भवानी वासना शक्तिराकृतिस्थाखिलाखिला। तन्त्रहेतुर्विचित्राङ्गी व्योमगङ्गा विनोदिनी। वर्षा च वार्षिका चैव ऋग्यजुस्सामरूपिणी। महानदी नदी पुण्या गण्यपुण्यगुणक्रिया। समाधिगतलभ्यार्था श्रोतव्या स्वप्रिया घृणा। नामाक्षरपरा देवी उपसर्गनखाञ्चिता। निपातोरुद्वया जङ्घा मातृका मन्त्ररूपिणी। आसीना च शयाना च तिष्ठन्ती भावनाधिका। लक्ष्यलक्षणयोगाढ्या ताद्रूप्या गणनाकृतिः। सैकरूपा नैकरूपा सेन्दुरूपा तथा कृतिः। समासतद्धिताकारा विभक्तिवचनात्मिका। स्वाहाकारा स्वधाकारा श्रीपत्यर्धाङ्गनन्दिनी। गम्भीरा गहना गुह्या योनिलिङ्गार्थधारिणी। शेषवासुकि संसेव्या चपला वरवर्णिनी। कारुण्याकार सम्पत्तिः कीलकृन्मन्त्रकीलिका। शक्तिबीजात्मिका सर्वमन्त्रेष्टाक्षयकामना। आग्नेया पार्थिवा आप्या वायव्या व्योमकेतना। सत्यज्ञानात्मिकानन्दा ब्राह्मी ब्रह्म सनातनी। अविद्या वासना माया प्रकृतिः सर्वमोहिनी। शक्तिर्धारण शक्तिश्च चिदचिच्चक्तियोगिनी। वक्त्रारुणा महामाया मरीचिर्मदमर्दिनी। विराट् स्वाहा स्वधा शुद्धा निरूपास्तिः सुभक्तिगा। निरूपिता द्वयी विद्या नित्या नित्यस्वरूपिणे। वैराजमार्गसञ्चारा सर्वसत्पथदर्शिनी। जालन्धरी मृढानी च भवानी भवभञ्जनी। त्रैकालिका ज्ञानतन्तुस्त्रिकालज्ञानदायिनी। नादातीता स्मृतिः प्रज्ञा धात्री रूपातिपुष्करा। पराजिता विधानज्ञा विशेषितगुणात्मिका। हिरण्यकेशिनी हेम ब्रह्मसूत्रविचक्षणा। असङ्ख्येय परार्धान्तस्वरव्यञ्जनवैखरी। मधुजिह्वा मधुमती मधुमासोदया मधुः। माधवी च महाभागा मेघगम्भीरनिस्वना। ब्रह्म विष्णु महेशादिज्ञाता व्यर्थविशेषगा। नाभौ वह्निशिखाकारा ललाटे चन्द्रसन्निभा। भ्रूमध्ये भास्कराकारा सर्वताराकृतिर्हृदि। कृत्तिकादिभरण्यन्त नक्षत्रेष्टर्चितोदया। ग्रहविद्यात्मिका ज्योतिर्ज्योतिर्विन्मति जीविका। ब्रह्माण्डगर्भिणी बाला सप्तावरणदेवता। वैराजोत्तम साम्राज्या कुमारकुशलोदया। बकुला भ्रमराम्बा च शिवधूती शिवात्मिका। मेरुविन्ध्यादिसंस्थाना काश्मीरपुरवासिनी। योगनिद्रा महानिद्रा विनिद्रा राक्षसाश्रिता। सुवर्णदा महागङ्गा पञ्चाख्या पञ्चसंहतिः। सुप्रजाता सुवीर्या च सुपोषा सुमतिः शिवा। सुप्रभा रक्तबीजान्ता हतकन्दर्पजीविका। समुद्रव्योम मध्यस्था व्योमबिन्दुसमाश्रया। सौभाग्यरसजीवातुः सारा सारविवेकदृक्। त्रिवल्यादिसु पुष्टाङ्गा भारती भरताश्रिता। नादब्रह्ममयी विद्या ज्ञानब्रह्ममयी परा। ब्रह्मनाडी निरुक्तिश्च ब्रह्म कैवल्यसाधना। कालकेय महोदारा वीर्यविक्रमरूपिणी। बडवाग्निशिखा वक्त्रा महाकबलतर्पणा। महाभूता महादर्पा महासारा महाक्रतुः। पञ्चभूता महाग्रासा पञ्चभूताधिदेवता। सर्वप्रमाणसम्पत्तिः सर्वरोगप्रतिक्रिया। ब्रह्माण्डान्तर्बहिर्व्याप्ता विष्णुवक्षो विभूषणी। शाङ्करी विधिवक्त्रस्त्रा प्रवरावरहेतुकी। हेममाला शिखामाला त्रिशिखा पञ्चलोचना। सर्वागम सदाचारा मर्यादा यातु भञ्जनी। पुण्यश्लोकप्रबन्धाढ्या सर्वान्तर्यामि रूपिणी। सामगान समाराध्या श्रोतृकर्णरसायना। जीवमोक्षैक जीवातुर्भद्रोदारविलोकना। तटित्कोटिलसत्कान्तिस्तरुणी हरिसुन्दरी। मीननेत्रा वरेन्द्राक्षी विशालाक्षी सुमङ्गला। सर्वमङ्गलसम्पन्ना साक्षान्मङ्गलदेवता। देहहृद्दीपिका दीप्तिर्जिह्वा पापप्रणाशिनी। अर्धचन्द्रोल्लसद्दंष्ट्रा यज्ञा वाटी विलासिनी। महादुर्गा महोत्साहा महादेवा बलोदया। डाकिनीड्या शाकिनीड्या साकिनीड्या समस्तजुट्। निरङ्कुशा नाकिवन्द्या षडाधाराधिदेवता। भुवनज्ञाननिःश्रेणिर्भुवनाकारवल्लरी। शाश्वती शाश्वताकारा लोकानुग्रहकारिणी। सारसी मानसी हंसी हंसलोकप्रदायिनी। चिन्मुद्रालङ्कृतकरा कोटिसूर्यसमप्रभा। सुखप्राणिशिरोरेखा सददृष्टप्रदायिनी। सर्वसाङ्कर्यदोषघ्नी ग्रहोपद्रवनाशिनी। क्षुद्रजन्तुभयघ्नी च विषरोगादिभञ्जनी। सदा शान्ता सदा शुद्धा ग्रहच्छिद्रा निवारिणी। कलिदोषप्रशमनी कोलावरपुरस्थिता। गौरी लाक्षणकी मुख्या जघन्याकृतिवर्जिता। माया विद्या मूलभूता वासवी विष्णुचेतना। वादिनी वसुरूपा च वसुरत्नपरिच्छदा। छान्दसी चन्द्रहृदया चैत्राच्छन्दभैरवी। वनमाला वैजयन्ती पञ्चदिव्यायुधात्मिका। पीताम्बरमयी चञ्चत् कौस्तुभा हरिकामिनी। नित्या तथ्या रमा रामा रमणी मृत्युभञ्जनी। ज्येष्ठा काष्ठा धनिष्ठान्ता शराङ्गी निर्गुणप्रिया। मैत्रेया मित्रविन्दा च शेष्यशेषकलाशया। वाराणसी वासलभ्या सार्या वर्तजनस्तुता। जगदुत्पत्ति संस्थान संहारत्रयकारणा। त्वमम्बा विष्णोः सर्वस्वं नमस्तेऽस्तु महेश्वरी। नमस्ते सर्वलोकानां जनन्यै पूर्णमूर्तये। सिद्धिलक्ष्मीर्महाकाली महालक्ष्मीर्नमोऽस्तु ते। सद्यो जातादि पञ्चाग्निरूपा पञ्चकपञ्चकम्। यन्त्रलक्ष्मीर्भवत्यादिराद्याद्येते नमो नमः। सृष्ट्यादिकारणाकार वितते दोषवर्जिते। जगल्लक्ष्मीर्जगन्माता विष्णुपत्नी नमोऽस्तु ते। नवकोटिमहाशक्ति समुपास्य पदाम्बुजे। कनत्सौवर्णरत्नाढ्या सर्वाभरणभूषिते। अनन्तनित्यमहिषी प्रपञ्चेश्वरनायकी। अत्युच्छ्रितपदान्तस्ते परमव्योमनायकी। नाकपृष्ठगताराध्ये विष्णुलोकविलासिनी। वैकुण्ठराजमहिषी श्रीरङ्गनगराश्रिते। रङ्गभार्या च भूपुत्री कृष्णे वरदवल्लभे। कोटिब्रह्मादिसंसेव्ये कोटिरुद्रादिकीर्तिते। मातुलुङ्गमयं खेटं सौवर्णचषकं तथा। पद्मद्वयं पूर्णकुम्भं कीरं च वरदाभये। पाशमङ्कुशकं शङ्खं चक्रं शूलं कृपाणिकां। धनुर्बाणौ चाक्षमालां चिन्मुद्रामपि बिभ्रतीम्। अष्टादशभुजे लक्ष्मीर्महाष्टादशपीठगे। भूमिनीलादिसंसेव्ये स्वामि चित्तानुवर्तिनि। पद्मे पद्मालया पद्मपूर्णकुम्भाभिशेषिते। इन्दिरा इन्दिराभाक्षी क्षीरसागरकन्यके। भार्गवी त्वं स्वतन्त्रेच्छा वशीकृत जगत्पतिः। मङ्गलं मङ्गलानां त्वं देवतानां च देवता। त्वमुत्तमोत्तमानां च त्वं श्रेयः परमामृतम्। धनधान्याभिवृद्धिश्च सार्वभौमसुखोच्छ्रया। आन्दोलिकादिसौभाग्यं मत्ते भाति महोदयः। पुत्रपौत्राभिवृद्धिश्च विद्याभोगबलाधिकम्। आयुरारोग्यसम्पत्तिरष्टैश्वर्यं त्वमेव हि। परमेश विभूतिश्च सूक्ष्मात् सूक्ष्मपरागतिः। सदयापाङ्गसन्दत्त ब्रह्मेन्द्रादिपदस्थितिः। अव्याहत महाभाग्यं त्वमेवाक्षोभ्यविक्रमः। समन्वयश्च वेदानामविरोधस्त्वमेव हि। निःश्रेयसपदप्राप्तिः साधनं फलमेव च। श्रीमन्त्रराजराज्ञी च श्रीविद्याक्षेमकारिणी। श्रीं बीजजपसन्तुष्टा ऐं ह्रीं श्रीं बीजपालिका। प्रपत्तिमार्गसुलभा विष्णुप्रथमकिङ्करी। क्लींकारार्थ सवित्री च सौमङ्गल्यादिदेवता। श्रीषोडशाक्षरी विद्या श्रीयन्त्रपुरवासिनी। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके। शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तु ते। पुनः पुनर्नमस्तेऽस्तु साष्टाङ्गमयुतं पुनः। सनत्कुमार उवाच। एवं स्तुता महालक्ष्मी ब्रह्मरुद्रादिभिः सुरैः समद्भिरार्तैर्दीनैश्च निःसत्त्वैर्भोगवर्जितैः ज्येष्ठाजुष्टैश्च निःश्रीकैः संसारात् स्वपरायणैः विष्णुपत्नी ददौ तेषां दर्शनं दृष्टितर्पणम्। शरत्पूर्णेन्दुकोट्याभधवलापाङ्गवीक्षण्येः सर्वान् सत्त्वसमाविष्टांश्चक्रे हृष्टावरं ददौ। महालक्ष्मीरुवाच। नाम्नां साष्टसहस्रं मे प्रमादाद्वा प्रियस्य कृत् कीर्तयेत्तत्कुले सत्यं वसाम्या चन्द्रतारकम्। किं पुनर्नियमाज्जप्तुर्मदेकशरणस्य च मातृवत्सानुकम्पाहं पोषकी स्यामहर्निशम्। मन्नाम स्मरतां लोके दुर्लभं नास्ति चिन्तितम्। मत्प्रसादेन सर्वेऽपि स्वस्वेष्टार्थमवाप्स्यथ। लुप्तवैष्णवधर्मस्य मद्व्रतेष्ववकीर्णिनः भक्तिप्रपत्तिहीनस्य वन्द्यो नाम्नां जपोऽपि मे। तस्मादवश्यं तैर्दोषैर्विहीनः पापवर्जितः जपेत् साष्टसहस्रं मे नाम्नां प्रत्यहमादरात्। साक्षादलक्ष्मी पुत्रोऽपि दुर्भाग्योऽप्यलसोऽपि वा अप्रयत्नोऽपि मूढोऽपि विकलः पतितोऽपि च अवश्यं प्राप्नुयाद्भाग्यं मत्प्रसादेन केवलम्। स्पृहेयमचिराद्देवाः वरदानाय जापिनः ददामि सर्वमिष्टार्थं लक्ष्मीति स्मरतां ध्रुवम्। इत्युक्त्वान्तर्दधे लक्ष्मीर्वैष्णवी भगवत्कला। सनत्कुमार उवाच। इष्टापूर्तं च सुकृतं भागधेयं च चिन्तितं स्वं स्वं स्थानं च भोगं च विजयं लेभिरे सुराः। तदेतत् प्रवदाम्यद्य लक्ष्मी नाम सहस्रकम्। योगिनः पठत क्षिप्रं चिन्तितार्थानमाप्स्यथ। गार्ग्य उवाच। सनत्कुमार योगीन्द्र इत्युक्त्वा सदयानिधिः अनुगृह्य ययौ क्षिप्रं तांश्च द्वादश योगिनः। तस्मादेतद्रहस्यं च गोप्यं जप्यं प्रयत्नतः। अष्टम्यां च चतुर्दश्यां नवम्यां भृगुवासरे पौर्णमास्याममायां च पर्वकाले विशेषतः जपेद्वा नित्यकार्येषु सर्वान् कामानवाप्नुयात्। श्रीमहालक्ष्मी सहस्रनाम स्तोत्रं सम्पूर्णम्।